హాయ్ అండి. మహాశివరాత్రి పర్వదిన శుభాకాంక్షలు కుందా వ్లాగ్స్ తరఫు నుంచి. ఈరోజు మా కాలనీలో జరిగిన వన్ ఆఫ్ ద హౌస్‌లో మహాశివరాత్రి అభిషేకాన్ని మీకోసం ఈ వీడియో ద్వారా మీ అందరికీ ఈశ్వర అనుగ్రహం కలగాలని కోరుకుంటూ ఈ వీడియో మీకోసం. ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्ण्यं भवावाजस्य सङ्गथे सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः काशीविश्वेश्वराय नमः क्षीरेण स्नपयामि ॐ दधिक्रावण्णो अकारिषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुं शितारिषत् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः काशीविश्वेश्वराय नमः दध्नास्नपयामि ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वस्सवितोत्पुनात्वच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः काशीविश्वेश्वराय नमः आज्येन स्नपयामि ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तवाशतीः मधुनक्तमुतोषसि मधुमत्पार्थिवगं व्रजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् काशीविश्वेश्वराय नमः मधुना स्नपयामि ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां अदाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो श्रीकाशीविश्वेश्वराय नमः शर्करया स्नपयामि ॐ याः फलिनीर्या अफलापुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः काशीविश्वेश्वराय नमः फलोदकेन स्नपयामि ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुषं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासञ्च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् ॐ इन्दुवार्यव्रतं स्थित्वा निराहारो महेश्वर नक्तं होष्यामि देवेश एकबिल्वं शिवार्पणम् ॐ निधनपतये नमः ॐ निधनपतान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वलाय नमः ॐ ज्वललिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ भवाय देवाय नमः ॐ शर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपते देवाय नमः ॐ रुद्राय देवाय नमः ॐ उग्राय देवाय नमः ॐ भीमाय देवाय नमः ॐ महते देवाय नमः ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगे
कौस्तुभमौलिमकुलधौतकचन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि नमः पार्वतीपतये हर हर महादेव भोला शंकर भगवान की जय। ॐ पर्याप्त्य अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवतु सर्वस्यात्ये सर्वस्य जित्ये सर्वमेव तेनाप्नोति सर्वं जयति देवसुदेव्याः अनन्तानन्तभोगो अस्तु।